नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य त्रयोदशकथायाः विषये आलोचनां करिष्यामः। एतस्याः त्रयोदशकथायाः शीर्षकस्य नाम भवति संगठनशक्तिः। तर्हि आगच्छन्तु तद्विषये विमर्शनं कुर्मः। एकस्मिन् ग्रामे एकः यात्रादलम् आसीत्। ग्रामस्य निकटे सूरजमल नामकः एकः धनिकः आसीत्। सूरजमलस्य एकः पुत्रः जातः। अतः सः गृहमुख्यमाहूय अवोचत्, गच्छ ग्रामादेकं यात्रादलमानयतु इति। गृहमुख्यः यात्रादलस्य मुख्येन साकं सम्भाषणम् अकरोत्। यात्रादलस्य मुख्यः अवोचत्, एकस्याम् एव रात्रौ 10 घटिकातः यात्रा आरब्धा भविष्यति, तथा 4 वादने समाप्स्यते। अस्मात् 5,000 रूप्यकाणि अहं नयामि। गृहस्य मुख्यः दिनं निश्चित्य आगच्छत्। निश्चिते दिने यात्रादलम् आगमत्। तेषामागमनात् परं सूरजमलः तेभ्यः यात्रादलेभ्यः 500 रूप्यकाणि अग्रिमं नाम एडवांस दत्तवान्, तथा अवशिष्टधनं यात्रायाः समाप्तेः परं दास्यामि इत्युक्तवान्। गृहमुख्यः ग्रामादागत्य सूरजमलं प्रति विषयमेनम् अवदत्। ततः परं कार्यक्रमस्य दिनमागमत्। रात्रौ 8 वादनतः बालकाः, युवकाः, युवत्यः, वृद्धाः सर्वे एकत्रिताः अभूवन्। बहुप्रतीक्षाया परं यात्रादलं रंगमंचं प्रति समाजग्मुः। कार्यक्रमस्य आरम्भः जातः। नृत्य गीतानि मनोमुग्धकराण्यासन् इति हेतोः सर्वे आनन्दिताः सन्तः उपभोगम् अकुर्वन्। 4 वादने कार्यक्रमस्य समाप्तिरभूत्। सूरजमलः अवशिष्टधनं दत्त्वा यात्रादलं प्रेषितवान्। यात्रादलस्थजनाः स्वस्वग्रामाभिमुखे निरगमन्। ग्रामस्य गमनमार्गे एकं घनारण्यमागमत्। यात्रादलस्य यात्रिणः घनारण्यं प्राविशन् हठादेव 3 चौराः यात्रादलस्थजनान्
आहुतवन्तः तेषां त्रयाणां चौराणां निकटे छुरिका खड्ग तथान्यानि मारणास्त्राण्यासन् तानि मारणास्त्राणि दर्शयित्वा लुण्ठितवन्तः चौराः। तदनु यात्रादलस्य यात्रिकाः अवदन् इदानीम् अस्मान् त्यजन्तु इति। परन्तु चौराणां मुख्यः अवदत् अस्मानेकं मधुरसङ्गीतं श्रावयन्तु ततः परं वयं त्यक्ष्यामः। यात्रादलस्य जनाः गीतं गातुं प्रारेभिरे। तेषां सङ्गीतं श्रुत्वा चौराणां मनः प्रफुल्लमभूत्। यः मृदङ्गं वादयन् आसीत् स अत्यन्तं चतुरः अभूत्। अतः सः अवोचत् धिक् तां धिक् तां धिक् ताम्। इत्थमेव मृदङ्गवादकस्य सङ्केतं सर्वे ज्ञातवन्तः। ततः चौरेभ्यः समुचितशिक्षां प्रदाय स्वस्वद्रव्याणि धृत्वा ग्रामाभिमुखम् आजग्मुः। नीतिशिक्षा संघटने अपारशक्तिः अस्ति। क्षुद्रक्षुद्रवस्तूनां संगठनेन बृहत्कार्यमपि सुचारुरूपेण साध्यते। यथा क्षुद्रघासेन निर्मितरज्जुवा मदमत्तहस्तिनमपि करायत्तं कर्तुं शक्नुमः। इत्थम् अद्य वयं त्रयोदशकथायाः विषये आलोचनां कृतवन्तः। श्वः चतुर्दशकथायाः विषये आलोचनां करिष्यामः। सर्वेभ्यः धन्यवादाः। नमो नमः।